श्रीगुरुभ्यो नमः। हरिः ॐ। कराग्रे वसते लक्ष्मीः, करमध्ये सरस्वती, करमूले तु गोविन्दः, प्रभाते करदर्शनम्। समुद्रवसने देवी, पर्वतस्तनमण्डले, विष्णुपत्नि नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। गोविन्देति सदा स्नानं, गोविन्देति सदा जपं, गोविन्देति सदा ध्यानं, सदा गोविन्दकीर्तनं। गङ्गे च यमुने चैव गोदावरी सरस्वती, नर्मदे सिन्धु कावेरी, जलेऽस्मिन् सन्निधिं गुरु। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं, जयावहं जपे नित्यम् अक्षय्यं परमं शिवम्। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं, प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्याद्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात्, करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। असतो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्योर्मा अमृतं गमय। ॐ शान्तिः शान्तिः शान्तिः। ब्रह्मार्पणं ब्रह्महविः, ब्रह्माग्नौ ब्रह्मणाहुतं, ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी, विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ, निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं, विहितमविहितं वा सर्वमेतत्क्षमस्व। जय जय करुणाब्धे श्रीमहादेव शम्भो। रामं स्कन्दं हनुमन्तं वैनतेयं वृकोदरं, शयने यस्मरेन्नित्यं दुःस्वप्नतस्य नश्यति। ॐ।